श्रीगुरुभ्यो नमः हरिः ॐ गणानाम् त्वा गणपतिगुम्भवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्त्वता न शृण्वन् नोतिभिः सीदसादलम् श्रीमहागणाधिपतये नमः अस्य श्रीरुद्रस्य प्रस्नस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्व एष रुद्रो देवता अग्निक्रतचरमायामिष्टकायागुंसदरुद्रीये जपाभिषेके विनियोगः नम शंभवे अग्निहोत्रात्मने अंगुष्ठाभ्या मयो भवदर्शपूर्णमात्म दर्जने्या शंकराय चातुर्मात्म मध्यमाभ्या मयस्कराय निरूपशुबंधात्मने नमः शिवाय ज्ञानश्तो मात् परेक निष्ठिका भ्यान नमः शिवनरायदा सर्वकृपात् परेक वरतलकरणुष्ठाभ्यान नमः नमो अग्निहोत्रात्मने हृदया यनमः मयो भवेदा दर्श पूनमसात्मने सुरसेस्माः नमः शंकरायदा चातुर्मास्यात्मने सिखाए वशट मयस्कराय च निरूढमसुबन्धात्मने नमः शिवायज न ज्योतिष्णोमात्मने नेत्रयाय वौषट् शिवतराय च सर्वक्रत्वात्मने हस्ताय फटो भूर्भोरस्वरोमिति दिग्बन्धः ध्यानम् आपातालनभस्तान्तभुवनब्रह्माण्डमाभिस्फुरत् ज्वालिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्दामृतैः अस्तोराप्लुतमेकमीशमनिशम् रुद्रानुवाकान् जलपन् जाये दीप्तसिद्धये ध्रुवपदम् विप्रोभिषिम् शिवम् ब्रह्माण्डम् व्याप्तदेहाभसित भुजङ्गैः कण्ठे कालाः कबर्दाः कलितशिकलाश्चण्डकोदन्नहर्षाः त्र्यक्षारुद्राक्षमाला भवामूर्तिभेदाः मूर्तिभेदाः रुद्राश्रीरुद्रलोक्तप्रकटितविभवाः प्रयच्छन्तु सौख्यम् ॐ नमो भगवते रुद्राय ॐ नम् नमस्ते रुद्रमन्यवहुतोदैषवे नमः नमस्ते अस्तु धन्वरे बाहुभ्या मतदे नमः यातयिषः शिवतमा शिवम् बभूवदे धनुः शिवा शरव्या यातभदया न रुद्रमृडया यादे रुद्रशिवातनोरघोरापापकाशिनी त्वया नस्तनुपाशन्तमया गिरिशन्ताभिजाकशी यामिषुम् गिरिशम् दहस्तेऽिभर्ष्यस्तवे शिवाङ्गिरित्वदाङ्गुरमाहिगुंसी पुरुषम् जगत् शिवे वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिजगदयक्ष्मकुंसुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्याभिषत् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असंयस्ताम्र अरुण उत बभ्रुः सुमङ्गलः ये चेमाकुम् रुद्रा अभितो दिक्षुश्रिलाः सहस्रजो वैशाकुम् येन जीमहे असंयोभसर्वदिलीलग्रीभो विलोहितः उदैनम् गोपा अदृशन्नदृशन्वदहार्यः हृदैनम् विश्वाभूतानि स दृष्टो मृडयाजिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधोये अस्य सत्त्वानोऽहन्तेर्भ्योकरम् नमः प्रमञ्जधन्वनस्त्वमुभयो रात्रियोर्जाम् याश्च देहस्तैलवः पराता भगवो अवदत्य स्वकम् सहस्राक्षसतेषुधे निशील्यशय्यानाम् मुखा शिवो नः सुमना भव विद्यन्धनः कपद्दिना विशल्या बाणवाकुम् उत अने सन्हस्येषव आभुरस्य निषङ्गतिः या ते हे धर्मेढुष्कमहस्ते बभूव ते धनुः तयास्मानुदस्तमयक्षया परिभुज नमस्ते अस्मायुधायानादताय धृष्णवे उभाभ्यामुददे नमो बाहुभ्याम् दवधम् वने परिदेहम् वनो विश्वतः अथोयुधिस्व भारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्भकाय त्रिपुरान्धकाय त्रियाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो नान्ये हिरण्यवाहवेशेनान्येदिशाञ्च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः स्वस्पिञ्जराय ऋषीमते पथीनां नम पदये नमो नमो बभृजाय विव्याधिनेन्नाम् नम पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां नम पदये नमो नमो जगताम् पदये नमो नमो रुद्रायाविने क्षेत्राणां पदये नमो नमः सूदाय पदये नो नमो रोहिताय सपदये वृक्षाणां पदये नो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नो नमो भवन्तये वाय पदये नो नम उच्चैर्घोषाय कङ्कयते भक्तीनां पदये नो नमः कृत्स्वीता यथावदे सत्त्वनाम् परये नमः नमः स्वहमानायनीं याधिन आं याधिनीनाम् पदये नमो नमः निशङ्गिणे सेनानाम् पदये नमो नमो निषङ्गिणयुजिवदेतस्कराणां पदये नमो नमो वञ्च देवश्रिवञ्चदेशायूनाम् पदये नमो नमो निजेदवे परिचरायारण्यानां पदये नमो नमश्रुकाविभ्यो जिघां सद्भ्यो विष्णदाम् पदये नमो नमो िमध्वान कञ्चलप्रबुन्धानां पदये नमो नम उष्णीषिणे गिरिजराजपुरुचानां पदये नमो न मिश्रमध्वानम् वामिभ्यश्च मो नमो नमः आदम् ेभ्यः प्रतिधानेभ्यश्च वो नमो नम आयच्छद्भ्या विश्वेभ्यश्च वो नमो नमाश्यद्भ्या विद्यद्भ्यश्च वो नमो नम आदिवेभ्यश्च यानेभ्यश्च वो नमो नमःभ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः स्वभाभ्यः स्वभावदिभ्यश्च वो नमो नमोऽश्वेभ्योऽस्वपदिभ्यश्च वो नमः मम आ व्याधिने नमो भ्य विविध्यन्तेभ्यश्च वानमानवगणाभ्यश्च कुम्भदेभ्यश्च वानमानवा वृत्सेभ्य वृत्सपतिभ्यश्च नमो व्रा व्रातपदिभ्यश्च वानमानवा गणेभ्य गणपतिभ्यश्च वानमानवाविरोपेभ्य विश्वरूपेभ्यश्च वानमानवा महद्भ्यः नमो वानमानवा रथिभ्य रथेभ्यश्च वानमानमारथेभ्यः धपतिभ्यो नमो वो नमो नम क्य संग्रहेतुभ्य वो नमो नमस्तक्षभ्योधकार वो नमो नम कुे कर्मभ्य वो नमो नम वो नमो नम इषुभ्यो धनभ्यो नमो नम मृगए्य शिभ्य वो नमो वो नम ah uh -huh. नमो भवाय च रुद्राय जनमः शर्वाय जपशुपदये जनमो नीलग्रीवाय जशि विकण्ठाय जनमः प्रवर्तिने संयुक्तकेशाय जनमः सहस्राक्षाय च शतसन्वने जनमोऽशाय जशिबिभीष्टाय जनमोऽधुष्टमाय च शमने जनमो ह्रस्वाय च वामनाय जनमो बृहदे च वपर्षीयदे चनमो वृक्षाय च संवर्धने जनमोऽग्र्याय च प्रथमाय जनम प्र� आशवे चाजगाय जनमशीघ्रयाय दशीभ्याय जनम ओन्याय चामस्रन्याय च नमस्रोतस्याय चीव्याय च नमो ज्येष्ठा जगनिष्ठा जनम पूर्भा जाप्रा जा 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 जनमो जा मध्यमाय जापल्भाय जनमो जघनियाय जबु जनमस्व्याय जल्दा जनमोयाम्याय जेम्याय जनमूर्भर जघल्याय जनमश्रोम्याय्याय जनमोवनयाय जगक्षा जनम श्रवाय ज प्रतिश्रवाय जनम आशुषेणाशुरथा जनम नमः सूर्याय च अमभिन्नते जनमो भन्मेये जवरोधने जनमो बिलिने जगत् मध्ये जनम श्रुताय जश्रुत सेनाय नमो दुं दुभ्याय जाहनन्याय जनमो धृष्णवे जप्रमृदाय जनमो धूताय जप्रहिताय जनमो निषङ्गिने जेषुमते जनमस्तीक्ष्णे धेशायुधे जनमस्वायुधाय ज सुधन्वने जनमश्रुत्याय जपत्साय जनमःकाट्याय जनीत्याय जनमस्सूद्याय जशरस्याय धनमो धाद्याय च वैशन्ताय जनमस्फूव्याय चाभट्याय जनमो वर्ष्याय च भर्ष्याय जनमो नमो मेघ्याय च विद्युत्याय च नम ईद्रियाय च तप्याय च नमो वाद्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमः स्ताम्राय च अरुणाय च जनमो शृङ्गाय च पशुपतये च नमः उग्राय ो नमस्ताराय ज नमः शम्भवे जमज भवे जनमशङ्कराय जमयस्कराय जनमः शिवाय ज शिवतराय जनमस्तीक्षाय चगोर्याय जनवर्याय जा भार्याय जनवप्रवरणाय धनोत्तरणाय जनम आचार्याय चालाद्याय जनमशिष्प्याय जघेण्याय जनमस्य गत्याय जप्रवाह्याय च

नमः जनमः्याय जनपन्न सज्जाय जनमावरमाणाय जाभिघ्नये जनम आखिददे जः प्रक्षिददे जनमावस्थियेभ्यो देवानागम् हृदयेभ्यानमाविक्षिणकेभ्यानमाविजृह्केभ्यानम आनिर्हतेभ्यानम आयिभर्गेभ्यः द्रापे अन्धसस्पते दरि ध्वन्ये लोहिता येषाम् मरुषाणामेषाम् मृषो नामानोपो येषाम् किञ्च नाम जाते शिवा शिवाभिस्वाह भेषजी शिवा हृद्रस्य भेषजी दयानामृगजीवसे हिमाकुम् रुद्राय तपसे क्रिनेक्षय धीराय प्रभामहे मदम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पृष्टम् ग्रामे अस्मिन्ननातुरम् मृणाना रुद्रातनामयस्कृधि क्षयद्वीराय नमसा विधे जयाश्च मनुराय ये भिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमान अर्भयम् मातमानमुक्षितम् मानाधिः पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानसो वेतन हे मानः आयुष्मानो गोषमानो अश्वेषुरिषः वीरान्मानो रुद्रभावितो हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्नेयद्वीलाय सुम्न्रभस्मेते अस्तु अस्वेत। रक्षाजराजनस्य हि श्रुतम् कर्तस संयुवानम् मृगन्न भीममुपहतृमग्रम् मृडाज हरिद्रेरुद्वस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणाहृद्रस्य हेतुर्व्रणत्वपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरामखवभ्यसंश्रमेध्वस्तोकायतनयाय मृडया निधृष्टमशिवदमशिवो नः सुमना भव परमे वृक्ष आयुधम्